नमः शिवाय। ॐ शिवकवच स्तोत्रम् विनियोगः अस्य शिवकवच स्तोत्रम् मंत्रस्य ब्रह्मा ऋषिः अनुष्टुप छन्दः श्री सदाशिवरुद्रो देवता ह्रीं क्लीं बीजम् श्री सदाशिव प्रीत्यर्थे शिवकवच स्तोत्र जपे विनियोगः। ॐ नमः शिवाय। ध्यानम् वज्रदंष्ट्रम् त्रिनयनम् कालकंठमरिंदमम् सहस्रकरमत्युग्रम् वंदे शंभुम उमापतिम् अथापरम सर्वपुराण गुह्यम् निःशेष पापौघारम् पवित्रम् जयप्रदम् सर्वविपत्प्रमोचनम् वक्ष्यामि शैवम् कवचम् हितायते। ऋषभ उवाच नमस्कृत्यम् महादेवम् विश्वव्यापिनमीश्वरम् वक्षे शिवमयं वरमा सर्वरक्षाकरं निर्णाम् शुचौ देशे समासीनो यथावत् कल्पितासनः जितेन्द्रियो जितप्राणश्चिन्तयेच्छिवमव्ययम् हृत्पुण्डरीकान्तसन्निविष्टम् स्वतेजसा व्याप्तन भूवकाशम् अतीन्द्रियं सूक्ष्ममनन्तमाद्यं ध्यायेत् परानन्दमयं महेशं। ध्यानावधूता अखिल कर्म बन्धः चिरं चिदानन्द निमग्न चेताः षडक्षरन्यास समाहितात्मा शैवेन कुरयात् कवचेन रक्षाम् मां पातु देवोऽखिल देवतात्मा संसारकूपे पतितं गभीरे यन्नाम दिव्यं वरमन्त्रमूलं धुनोतु मे सर्वमघं हृदिस्थं सर्वत्र मां रक्षतु विश्वमूर्ति ज्योतिर्मयानन्दघनश्चिदात्मा आणूरणीयानुरुशक्तिरेकः स ईश्वरः पातु भयादशेषात् यो भूस्वरूपेण विभर्ति विश्वं पायात् स भूमेर्गिरिशोष्टमूर्तिः योपां स्वरूपेण नृणां करोति संजीवनं सोवतु मां जलेभ्यः कल्पावसाने भुवनामि दग्ध्वा सर्वाणि यो नृत्यतु भूरि लीलः सकालरुद्रोवतु मां दवाग्नेः वात्यादिभीतेरखिलाच्च तापात् प्रदीप्त विद्युत्कनकावभासो विद्यावराभीतिकुठारपाणिः चतुर्मुखस्तत्पुरुषस्त्रिनेत्रः प्राच्यां स्थितं रक्षतु मामजस्त्रं कुठारवेदाङ्कुशपाशशूलः कपालढक्काक्षगुणान् दधानः चतुर्मुखो नीलरुचिस्त्रिनेत्रः पायाधघोरो दिशि दक्षिणास्यं कुन्देन्दुशङ्खस्फटिकावभासो वेदाक्षमाला वरदाभयाङ्कः त्र्यक्षश्चतुर्वक्त्र उरुप्रभावः सद्योधिजातो वतु मां प्रतीच्यां वराक्षमाला भयटङ्कहस्तः
सरोज किंजल्प समानवर्णः त्रिलोचनश्चारु चतुर्मुखो माम पायादुदीत्यां दिशि वाम देवः वेदाभयेष्टाङ्कुशपाशटङ्क कपालढक्काक्षकशूलपाणिः सितद्युतिः पञ्चमुखो वतानम् आमीशान ऊर्ध्वं परम प्रकाशः मूर्धानमव्यान मम चंद्रमौलिः भालं ममाव्यादघ भालनेत्रः नेत्रे ममाव्याद भगनेत्रहारी नासां सदा रक्षतु विश्वनाथः पायाच्युतौ मे श्रुतिगीतकीर्तिः कपोलमव्यात सततं कपाली वक्त्रं सदा रक्षतु पञ्चवक्त्रो जिह्वां सदा रक्षतु वेदजिह्वः कंठं गिरीशो वतु नीलकंठः पाणिद्वयं पातु पिनाकपाणिः दोर्मूलमव्यान मम धर्मबाहुः वक्षः स्थलं दक्षमखान्तकोऽव्यात् ममोदरं पातु गिरीन्द्रधन्वा मध्यं ममाव्यान्मदनान्तकारी हेरम्बतातु मम पातु नाभिं पायात्कटीं धूर्जटिरीश्वरो मे ऊरुद्वयं पातु कुबेरमित्रो जानुद्वयं मे जगदीश्वरोऽव्यात् जङ्घायुगं पुङ्गवकेतुरव्यात् पादौ ममाव्यात् सुरवन्द्यपादः महेश्वरः पातु दिनादिया मे मां मध्यया मे वतु वामदेवः त्रिलोचनः पातु तृतीयया मे वृषध्वजः पातु दिनान्त्यया मे पायान्निषादौ शशिशेखरो मां गङ्गाधरो रक्षतु मां निशीथे गौरीपतिः पातु निशावसाने मृत्युञ्जयो रक्षतु सर्वकालम् अन्तःस्थितं रक्षतु शङ्करो मां स्थाणुः सदा पातु बहिःस्थितं मां तदन्तरे पातु पतिः पशूनां सदा शिवो रक्षतु मां समन्तात् तिष्ठन्तमव्याद्भुवनैकनाथः पायाद्व्रजन्तं प्रमथाधिनाथः वेदान्तवेद्यो वतु मां निषण्णं मामव्ययः पातु